समीपतः एव आगच्छन् एव आगच्छन् एव आगच्छन् दीर्घ संधि समीपतः एव आगच्छन् अरे अरे सर्वां वार्तां शृण्वन् एव अहम् शृण्वन् एव अहम् शृण्वन् एव अहम् ओके अत्र संधि अस्ति शृण्वन् एव शृण्वन्नेव अनुनासिकसन्धि शृण्वन् एव अहं शृण्वन्नेवाहम् अत्र दीर्घसन्धि शृण्वन् धन एव अधिक अहं शृण्वन्नेव अहम् अत्र आगच्छम् अत्र आगच्छम् किम् आगच्छम् अत्र आगच्छम् पश्यन्तु किं वदति इति समीप से ही आते हुए अरे अरे सारी वार्ता सुनते हुए ही मैं यहाँ आया हूँ ओके लाइक दिस वे ही सेज अहम विशालकाय बलशाली पराक्रमी च मैं विशाल शरीर वाला बलशाली और पराक्रमी हूँ सिंह वा स्यात् अथवा अन्यः कोऽपि शेर हो या अन्य कोई भी वन्य पशुन तु तुदंतम जंतुमहम वन्य पशुन तुदंतम जंतुमहम तुदंतन टीज और टू गिव लॉट ऑफ प्रॉब्लम्स To disturb someone, okay? Vanyapashuntu tudantam jantumaham jantum aham jantumaham vyanjana sandhi jantumaham swashundena pothayam swashundena pothayam marishyami kim karishyami pashyantu atra वन्य पशुओं को तंग करने वाले जंतु को मैं अपनी सुंड से पटक पटक कर मार डालूंगा पोथयित्वा स्वशुंडेन पोथयित्वा ओके स्वशुंडेन पोथयित्वा अधुना किं पथ वदति इति पश्यतु अतः अहमेव योग्यः वनराजपदाय अतः वनराज पद के लिए मैं ही योग्य हूँ अथवा अतः वनराज पद के लिए मैं ही योग्य हूँ वानरः वदति अरे अरे एवं वा अरे अरे एवं वा शीघ्रमेव गजस्य अपि पृच्छं विधूय वृक्षोपरि आरोहति अरे अरे क्या ऐसी बात है शीघ्र ही हाथी की पूछ खींचकर वृक्ष के ऊपर चढ़ जाता हूँ Who told this sentence? वानर monkey told the sentence. How the monkey was teasing a lion? In the same way, here the monkey tried to tease the elephant. Okay, dear students, have you understood this? So, let me tell you one more time all this in Hindi Anuvada so you can understand. का कहा कौवा अरे अरे क्या बोलती हो यदि मैं काला रंग वाला हूँ तो तुम कौन सी गोरे शरीर वाली हो और भी एक बात तुम भूल रही हो कि मेरी सत्य प्रियता तो लोगों के लिए उदाहरण स्वरूप है यदि असत्य बोलोगे तो कौवा काट लेगा इस प्रकार से हमारा परिश्रम और एकता तो विश्व प्रसिद्ध है इसके अलावा कौवे जैसा जागरूक विद्यार्थी ही छात्र आदर्श छात्र माना जाता है उसके ऊपर कोयल कहती है आत्म प्रशंसा से क्या लाभ आत्म प्रशंसा मत करो क्या याद नहीं है कि कौवा काला कोयल काली
कोयल और कौवे में क्या भेद है? वसंत ऋतु आने पर कौवा कौवा रह जाता है और कोयल कोयल हो जाती है। तो कौवा कहता है, अरे दूसरों पर निर्भर, मैं यदि तुम्हारी संतान को न पालूं तो कोयल कहाँ होगी? इसलिए करुणापरायण पक्षी सम्राट मैं कौवा ही हूँ। हाथी, अभी हाथी कहता है, समीप से आते हुए, अरे मतलब समीप से आते हुए, इट इज़ इन द ब्रैकेट, ओके, अरे अरे सारी वार्ता सुनते हुए ही मैं यहाँ आया हूँ। मैं विशाल शरीर वाला, बलशाली और पराक्रमी हूँ। शेर हो या कोई भी हो, वन्य पशुओं को तंग करने वाले जंतु को मैं अपने सुंड से पटक पटक कर मार डालूंगा। अतः वनराज के पद के लिए मैं ही योग्य हूँ। अभी वानर क्या करता है देखिए। अरे अरे क्या ऐसी बात है? इसलिए वो क्या मन में क्या बोल रहा है अभी वानर? शीघ्र ही हाथी की पूंछ खींचकर वृक्ष के ऊपर चढ़ जाता हूँ। ओके बच्चों, ये समझ में आ गया? अभी हम आगे का देखेंगे। इसका अन्वय और प्रश्नार्थ देख लेते हैं। अन्वय, श्लोक का अन्वय देखते हैं। काकः कृष्णः पिकः कृष्णः पिककाकयोः को भेदः? वसंत समये प्राप्ते काकः काकः पिकः पिकः। एतस्य श्लोकस्य अन्वयः अन्येकवारं वदामि, पश्यन्तु। काकः कृष्णः पिकः कृष्णः पिककाकयोः को भेदः? वसंत समये प्राप्ते काकः काकः पिकः पिकः। अधुना शब्दार्थं पश्यतु। अनृतम्, अलिकम्, असत्य। आत्मश्लाघ्या, अति विकथनम्, आत्मश्लाघा। शृण्वन् एव अहम्, आकर्णयन् एव अहम्, सुनते हुए ही मैं। पोथयित्वा मारयिष्यामि, पीडयित्वा हनिष्यामि, पटक पटक कर मार डालूंगा। विधूय, आकर्ष, खींच कर। अधुना वयं सर्वे विलोम शब्दाः पश्यामः। अनृतम्, सत्यम्। करुणापरः, अकरुणः। समीपतः, दूरतः। विशालकायः, लघुकायः, क्षीणकायः। अधुना एकपदेन उत्तरं लिखत पश्यन्तु। कस्य सत्यप्रियता तु जनानां कृते उदाहरणस्वरूपा? कस्य सत्यप्रियता तु जनानां कृते उदाहरणस्वरूपा? उत्तर, काकः, काकस्य। कस्य, काकस्य। कीदृशः विद्यार्थी एव आदर्शछात्रः मन्यते? कीदृशः विद्यार्थी आदर्शछात्रः इति मन्यते? उत्तरं वदन्तु भवन्तः, चिन्तयतु, तदनन्तरं उत्तरं वदन्तु। हाँ, अनन्तरं पश्यन्तु। अहम् एव करुणापरः पक्षी सम्राट् इति कः कथयति? काकः कथयति। कान् तुदन्तं जन्तुमहं स्वशुण्डेन पोथयित्वा मारयिष्यामि? कान् तुदन्तं, कान् तुदन्तं जन्तुमहं स्वशुण्डेन पोषयित्वा मारयिष्यामि? हा,
कान वदन्तु उत्तराणि वदन्तु कान अहम प्रश्नं पृच्छामि वा कान इति हां तस्य उत्तरं वदन्तु वन्यपशून कान वन्यपशून द्वितीय उत्तरं वदन्तु कीदृशः विद्यार्थी एव आदर्श छात्रः मन्यते काकचेष्टः विद्यार्थी आदर्श छात्रः इति मन्यते पूर्णवाक्येन उत्तरं लिखतु काकः पिकं किं तर्कं दत्त्वा पक्षिसम्राट् इति कथयति काकः पिकं किं तर्कं दत्त्वा पक्षिसम्राट् इति कथयति काकः पिकम् इदं तर्कं दत्त्वा पक्षिसम्राट् इति कथयति रे परभृत् अहं यदि तव सन्ततिं न पालयामि तर्हि कुत्र स्युः पिकाः अतः अहमेव करुणापरः पक्षिसम्राट् काकः गजः आत्मानं वनराजपदाय कथं योग्यं सिद्ध्यति गजः आत्मानं वनराजपदाय कथं योग्यं सिद्ध्यति गजः आत्मानं वनराजपदाय एवं प्रकारेण योग्यं सिद्ध्यति अहं विशालकायः बलशाली पराक्रमी च वन्यपशून् तु तुदन्तं जन्तुमहं स्वशुण्डेन पोथयित्वा मारयिष्यामि किमन्यः कोऽप्यस्ति एतादृशः पराक्रमी अतः अहमेव योग्यः वनराजपदाय इति अधुना यथा निर्देशम् उत्तरं पश्यामः काकचेष्टः विद्यार्थी एव आदर्शछात्रः मन्यते अस्मिन् वाक्ये कर्तृपदं किम् अस्ति वदन्तु कर्तृपदं किम् अस्ति इति वदन्तु सर्वे चिन्तयतु तदनन्तरं वदन्तु विद्यार्थी एव आदर्शछात्रः मन्यते ओके सो कः मन्यते विद्यार्थी मन्यते कर्तृपदं किम् अस्ति विद्यार्थी वन्यपशून् तु तुदन्तं जन्तुमहं स्वशुण्डेन पोथयित्वा मारयिष्यामि क्रियापदं किम् अत्र अस्ति मारयिष्यामि क्रियापदम् अस्ति पीडयन्तम् इत्यस्मिन् कः शब्दः अत्र प्रयुक्तः पीडयन्तं पश्यन्तु उत्तरं किम् अस्ति इति तुदन्तं वन्यपशून् तु तुदन्तं जन्तुमहं स्वशुण्डेन पोषयित्वा मारयिष्यामि विशेष्यपदम् अर्थं नौन् किम् अत्र अस्ति जन्तुम् प्रश्नक्रमाङ्क सत्यम् इत्यस्य विलोमपदं किम् अस्ति सत्यं पश्यतु सत्यं किम् अस्ति विलोमपदं विलोमपद अपोजिट् अनृतम् अधुना अत्र अव्ययपदं किं न अस्ति अस्ति न पृच्छति किं न अस्ति तर्हि यदि अव्ययः अस्ति अपि अव्ययः अस्ति हा तदनन्तरं किम् अव्ययः अस्ति च अव्ययः अस्ति अतिवित् कथनम् अव्ययः न अस्ति अतिवित् कथनम् अधुना अत्र अव्ययः न अस्ति एतत् अस्य उत्तरम् अस्ति भवन्तः सर्वे एतानि सर्वाणि प्रश्नानि लिखन्तु तदनन्तरं